ॐ या देवी मधुकैटभप्रमथिनी या माहिषोन्मूलिनी या धूम्रेक्षणचण्डमुण्डदमनी या रक्तबीजाशिनी या शुम्भादिनिशुम्भदैत्यदमनी या सिद्धलक्ष्मीः परा सा चण्डी नवकोटिशक्तिसहिता मां पातु विश्वेश्वरी। मातर्मे मधुकैटभग्निमहिष प्राणापहारोद्यमे हेळा निर्मित धूम्रलोचनवधेः चण्डमुण्डार्दिनी निःशेषीकृत रक्तबीजतनुते नित्ये निशुम्भापहे शुम्भध्वंसिनि संहरासु दुरितं दुर्गे नमस्तेऽम्बिके। माता महाराज्ञी की जय।